लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिसिद्धार्थसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति साममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि तदेव लग्नं सुदिनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते स्मरामि हस्तेषां जयस्तेषां कुलस्तेषां पराजया येषामिन्दीवरश्यामो हृदयस्थो जनार्दन यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मर्ये सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं भजामि शरणं हरिं सर्वेष्वारम्भकालेषु त्रयस्ते भुवनेश्वर देवादिसन्तु नः सिद्धिं ब्रह्मेशान जनार्दन विश्वेशं माधवं शुण्डिं दण्डपाणिं च भैरवम् वन्दे काशीं गुहां गङ्गां भवानीमणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा